ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। सर्वेभ्यो नमो नमः। मम नाम सौम्यसरिता महाराणा। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्रीरणबीर परिसरस्य शिक्षाशास्त्री प्रथम वर्षस्य छात्रा अस्मि। मम अनुक्रमाङ्कः भवति 370। मम पत्रं भवति प्रथमपत्रम् अर्थात् समसामयिकं भारतं शिक्षा च। अस्य प्रथम अन्वितिमध्ये मम विषयं भवति वैदिकशिक्षायाः स्वरूपम् उद्देश्य पाठ्यक्रम शिक्षणविधयः गुरुशिष्यसम्बन्धः च। अस्मिन् विषये अहं किञ्चित् वक्तुम् इच्छामि। वैदिकशिक्षा संस्कृतसाहित्ये वेदानां स्थानं सर्वोपरि वर्तते। अस्मिन् भूमण्डले समुपलब्धेषु विविधभाषागतप्राचीनसाम्ययुगेषु च सर्वप्राचीनतमयुगः वैदिकयुगः इति अङ्गीक्रियते। वैदिकयुगः भारतीयसभ्यतायाः अस्मान् बुद्धजन्मपर्यन्तं मन्यन्ते, अर्थात् प्रथमसप्तद्याम् आरम्भात् षष्ठसप्तद्यां पर्यन्तम् आसीत्। वैदिकसाहित्ये एतस्मिन् वेदे सह वेदाङ्गानि उपनिषदश्च सर्वे समायान्तानि। भारतदेशे शिक्षा नाम सनातनी परम्परा वर्तते। शिक्षायाः सम्बन्धः वैज्ञानिकसिद्धान्तैः समाजितः आसीत्। ब्राह्मण क्षत्रिय वैश्य शूद्र नामधेयाः चत्वारः वर्णाः सन्ति। ब्राह्मणः स्वजीवनं विद्या अध्ययनार्थम् अर्पितवान्। क्षत्रियेषु स्वजीवनं युद्धस्य कृते विजययो वा अर्पितवान्। ते शासनकार्यस्य श्रेष्ठः आसन्। वैश्यानां जीवनं व्यापारार्थम् आसीत्। प्राचीनभारते अप्रमुखावस्थाम् अपि आसीत्। तत्र चत्वारः आश्रमः यथा ब्रह्मचर्य आश्रम, गृहस्थाश्रम, वानप्रस्थाश्रम, सन्यासाश्रम। वैदिकशिक्षायाः प्रकारः। वैदिककाले शिक्षायाः द्वौ प्रकारः आसीत्, यथा पराविद्या सामान्यशिक्षा, अपराविद्या विशिष्टशिक्षा। अतः सामान्यशिक्षा आध्यात्मिका आसीत्। पराविद्या अन्तर्गतं वैदिकसाहित्यं, धर्मशास्त्रं, नीतिशास्त्रम् अध्ययनम्, इन्द्रियनिग्रह, धर्मानुकूल आचरणम्, ईश्वरभक्ति, सन्ध्यावन्दना, यज्ञादि क्रियाणां वर्णनं भवति। आध्यात्मिकशिक्षा परलौकिका तथा मोक्षप्राप्ति साधनं मन्यते। एतस्य अनुरूपं ब्रह्म सत्यं जगन्मिथ्या इति उक्ति अयं पर्यन्तं चरितार्थम् अस्ति। प्राचीनकाले पराविद्याया अर्थात् आध्यात्मिकविद्याया अधिकं महत्त्वम् आसीत्। धर्म अर्थ काम मोक्ष जीवनस्य प्रमुखः भवति। विशिष्टशिक्षा चत्वारभागेन विभक्ता अस्ति, यथा अव्यावसायिकशिक्षा, चिकित्साशिक्षा, वाणिज्यशिक्षा, स्त्रीशिक्षा इत्यादि। अपराविद्या अन्तर्गतं भाषा, व्याकरणं, गणितशास्त्रं, कृषि, पशुपालनं, सङ्गीत एवं नृत्यकला, कौशलम्, अर्थशास्त्रं, राजनीतिशास्त्रं, भूगोलशास्त्रं, प्राणविद्या, सर्पविद्या, तर्कशास्त्रं, ज्योतिषशास्त्रम्, आयुर्विज्ञानं, व्यायामं, गुरुकुलव्यवस्था अस्ति। वैदिककाले शिक्षायां स्तरद्वयम् आसीत्, यथा प्राथमिकशिक्षा, उच्चशिक्षा। प्रारम्भिकशिक्षाया ब्राह्मणः आधिपत्यं न आसीत्। अस्य आरभ्य 6 वर्षवयसि विद्यारम्भसंस्कारेण भवति। एषः समस्तजातीनां बालकृते अनिवार्यः आसीत्। एतस्य अभिप्रायः यत् समग्रजातिबालकाः प्राथमिकशिक्षायाः ग्रहणं कर्तुं शक्नुवन्ति स्म। उच्चशिक्षा। प्राचीनकाले सर्वप्रथमं प्राथमिकशिक्षायाः एव व्यवस्था आसीत्, किन्तु सामाजिकप्रगतेः विकासने सह शिक्षायाः विषयेषु अपि बुद्धिः जाता। वैदिकशिक्षायाः उद्देश्यानि। वैदिकशिक्षायाः कानिचन उद्देश्यानि सन्ति, यथा मोक्षप्राप्ति, धर्माचरणं, चारित्रिकविकासः, शारीरिकविकासः, धर्मोपार्जनं। मोक्षप्राप्ति तदानीं चतुर्वर्गस्य आधारेण प्रचलिता आसीत्। चतुर्वर्गेषु धर्मः, अर्थः, कामः, मोक्षेषु चतुर्वर्गस्य महत्त्वम् आसीत्। धर्माचरणं। वैदिकयुगे शिक्षायाः सम्बन्धः धर्म आसीत्।
वस्तुतः वैदिकशिक्षा तु धर्मानुप्रणीता आसीत्। चारित्रिकविकासः वैदिकयुगे चरित्रस्य महत्त्वपूर्णं स्थानम् अस्ति। वैदिकशिक्षायाः परमम् उद्देश्यं चरित्रनिर्माणं। सच्चरित्रेण शत्रुः अपि पराजितः भवति। शारीरिकविकासः वैदिकशिक्षायां शारीरिकविकासः अपि भवति स्म। शरीरम् एव धर्म आचरणस्य हेतुभूतं स्वीक्रियते स्म। धर्मोपार्जनम् एव वैदिकशिक्षायाः उद्देश्यम् आसीत्। मुख्य उद्देश्यानि अपि कानिचन सन्ति, यथा ज्ञाने अनुभूत्या च बलप्रदानं, चित्तवृत्तिनिरोधः, ईश्वरभक्त्या धार्मिकया च समावेशः, नागरिकसमावेशः, कर्तव्यपालनस्य भावनायाः समावेशः इति। वैदिककाले शिक्षायाः मुख्यविधयः। वैदिकयुगे विधीनां महत्त्वपूर्णम् उपयोगम् आसीत्। अनुकरण, आवृत्ति एवं कंठस्थविधयः, व्याख्या एवं दृष्टान्तविधयः, प्रश्नोत्तरवादविवाद एवं शास्त्रार्थविधिः, कथनप्रदर्शनम् एवं अभ्यासविधिः, तर्कविधिः, श्रवणमननचिन्तनविधिः। गुरुशिष्यसम्बन्धः प्राचीनभारतीयशिक्षायाः सर्वश्रेष्ठविशेषता गुरुशिष्यसम्बन्धस्य एव आसीत्। तत्र तेषां सम्बन्धः संस्थाकारणात् न अपितु साक्षात् परमकर्तव्यकारणात् आसीत्। शिक्षकं प्रति छात्रस्य कर्तव्यम्। हृदयसम्मानम्, आज्ञापालनं, राजमाता पिता देवता इव स्थानं, सेवा प्रथमं कर्तव्यम्। छात्रं प्रति शिक्षकस्य कर्तव्यम्। वैदिकऋषये गुरोः छात्रस्य बौद्धिक आध्यात्मिकता पितापुत्रवत् व्यवहारः, गुरुशिष्यसम्बन्धः, स्नेहसम्मान, विश्वस्य कर्तव्यं भावनायुक्तम् आसीत्। वैदिकशिक्षायाः मुख्यविशेषता मुख्यतः वैदिककाले 16 संस्काराः सन्ति। तन्मध्यात् मुख्यं 3 संस्काराः सन्ति। ते यथा विद्यारम्भसंस्कारः, उपनयनसंस्कारः, समावर्तनसंस्कारः। विद्यारम्भसंस्कारः अयं संस्कारः बालकस्य प्राथमिकशिक्षायाः आरम्भकाले भवति। विद्वद्भिः एतस्य कृते अक्षरस्वीकरणम् इति पदप्रयोगः अपि कृतः। अनेन स्पष्टं यत् अत्र बालकस्य अक्षरं ज्ञानं कार्यते। उपनयनसंस्कारः एषः संस्कारः तदा भवति स्म यदा बालकः गुरुसंरक्षणे वैदिकशिक्षायाः आरम्भं करोति स्म। उपनयन शब्दस्य शाब्दिक अर्थः भवति अस्ति समीपं प्रति नयनं। शब्दान्तरेण वदामः चेत् बालकः वैदिकशिक्षायाः प्राप्तये गुरुसमीपं नीयते। गुरुः बालकं प्रथमं गायत्रीमन्त्रं एषः संस्कारः ब्राह्मण क्षत्रिय वैश्य त्रयाणां वर्णानां कृते अनिवार्य। तदनन्तरं समावर्तनं संस्कारः। एषः संस्कारः तदा भवति यदा छात्रः स्वयं वैदिकशिक्षां समाप्तं भवति। समावर्तनस्य शाब्दिक अर्थः भवति पूर्वप्रत्यावर्तनम् इति। दीक्षान्तकार्यक्रमः छात्रः प्रायेण 15 वर्षवयसि ब्रह्मचर्यपरित्यागं करोति इति विरमामि। जय